श्रीरामरक्षास्तोत्र रक्षास्तोत्र श्रीगणेशाय नमः ॐ अस्य श्रीराम रक्षास्तोत्र శ్రీసీత రామచంద్రో దేవత అనుష్టూపందా సీతీమహనుమానకీలకం శ్రీరామచంద్రపి రామరక్షాస్తోత్రపే వినియోగాథ ధ్యానం ధ్యా దా జానుభావు ధుతచరధనుషం బద్ధ పద్మాసనస్త పీతం వాసో వసకమలదల స్పర్ధినేత్రం ప్రసన్న వామాకారూఢ సీతముఖకమీల లోచనం నీరధాము నానాలంకారీప్తమురుజట మండలం రామ इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तर एकैकक्षरं एक एक पुंसः महापातकनाशन धात्वा निलोत्पल श्यामं रामं राजीवलोचनं जानकीलक्ष्मणोत जटा मुकुटमण्डितम् सासी तू दनो बाण पाणी चला स्विलया जग ध्रा आविर्भूतं अजम रामरक्षापटे प्राज्ञा पापग्नि सर्वकामदा शिरो मे राघव भालन्दशरात्मज शरात्मजा कौसल्यो पातु पाश्वापियुती घराण पाखत मुखं संवत्सला जिव्या विद्या निधी पाहू विद्यानिधि पातु वंदिता स्कंदो दिव्या इध पाुजे भक्त अपने शकार मुखा करो सितापति पातुर मध्यं पातु खरद्वंशी नाभिजाम्बवदाश्रया सुग्रीवेशकटी पातु शक्तिनि हनुमन् प्रभु उरुरगुत्तमा पातु रक्षाकुलविनाशकृत जानुनी शैतकृत् पातु जङ्घे दशमुखात्मका पादो विभीषण श्रीद पातु रामोऽखिलमो एता रामबलोपेता रक्षया सुकृति पठेत् सचिराय सुखी पुत्री विजयी विनयी भवेत् पातालभूतलयोमचारिण शब्दचारिण न द्रष्टमपि शक्तस्ते रक्षितं रामनामपि रामेति रामभद्रेति रामचन्द्रेति वा स्मरं नरो न लिप्यते पापे भक्तिमुक्ति च विन्दति जगेदेकमन्त्रेण रामरक्षा विरक्षितं के धारतस्य करस्ता सर्वसिद्धये वज्रपञ्जेरणामेध यो राम कवचं स्मरेत् अव्यातज्ञ सर्वत्र लभते जयमङ्गलम् अधिष्टवन्यता स्वप्ने राम मम हरा तथा लिखित्वा प्राप्त प्रबुद्धो बुधकौशिकः आरामकल्पवृक्षाणा विराम सकलापदम् अभिराम श्रीलोकान्ना राम तरुणरूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णार्जुनाम्बरु फलमुलाशिनादान्तो तापस्यो ब्रह्मचारिणो पुत्रो दशरथस्तैतो भ्रातरो रामलक्ष्मणो शरण्य सर्वसत्त्वाना श्रेष्ठ सर्वधनुषता रक्षाकुलनिहान्तारोयेतानो रघुत्तमो हत्तसज्जधनुषा विशुश्रूषा भक्षया शुगन्निषङ्गशङ्गिनो शंग रक्षणाय मम रामलक्ष्मणा ಅೋಗ್ರತಃ ಪತಿ ಸದೈವ ಗಚ್ಚತ स नद् कवच खड्गी चपवा नरुव्हा राम पातु राम लक्ष्मण रामो दशरथी शूरो लक्ष्मणानुचरो बली काकुस पुरुष पूर्ण कौसल्यो रघुत्तम वेदायज्ञेशा विपुराण पुरुषोत्तम वल्लभ श्रीमान प्रमे पराक्रम ए जप नित मद्भक्त श्रद्धान्विता अश्वमेधादिकं पुण्यं संप्रापनोती He's राम दुर्वादन श्यामं पद्माक्षपितवाससं स्तुवन्ती नाम विधिर्वेदे संसारिनो नरा रामलक्ष्मणं पूर्वचं रघुवरं सीतापतिसुन्दरं काकुस्तकरुणानवगुणनिधि विप्रं प्रियं धार्मिकं राजेन्द्रं सत्यसन्दनधशरथतनयं श्यामलं शान्तमूर्ति वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावनारि रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सि पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकरकश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरण शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्व मे राम रामचन्द्रोदयालो दयालो नन्वि जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तमु वन्दे रघुनन्दन लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं चित्तेन्द्रियं बुद्धिमतावरिष्टं वातात्मजं वानरीतमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्त राम रामेतीं मधुरं मधुराक्षरम् आरुह्यं कविता शाकाः वन्दे वाल्मीकिकोकिलम् पारतारं दातारं सर्वदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भव अर्जनं अर्जुनं सुखसम्पदा तर्जनं यमदूताना राम रामेति गर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेनाभियता निशाचरचमो रामाय तस्मै नमः रामा नास्ति परायणं परतरम् रामस्य दासोऽस्मे रामे चित्तलया सदा भवतु मे गो राम मामुन्दरा राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामो वरानने रामनाम वरानने रामनाम वरानने, राम वरानने।, राम वरानने।, राम वरानने। इति श्रीबुधकौशिकविरचितः श्रीराम रक्षास्तोत्रसम्पूर्ण श्रीसीतारामचन्द्रार्पणमस्तु